श्रीसुब्रह्मण्य भुजंगम सदा बालरूपापि विघ्नाद्रिहंत्रि महादंति वक्त्रापि पंचाश्यमान्या विधींद्रादि मृग्य गणेशाभिधामे विधत्तां श्रियं कापि कल्याणमूर्तिः न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यं चिदेका षडास्या हृदि द्योतते मे मुखानि सरन्ते गिरश्चापि चित्रम् मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चित्तगेहं महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालं यदा सन्निधानं गता मानवामि भवाम्भोधिपारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरेय आस्ते तमीरे पवित्रं पराशक्तिपुत्रं यथाब्धेस्तरङ्गा लयं यान्ति तुङ्गाः तथैवापदः सन्निधौ सेवतां मे इति वोर्मि पङ्क्तिर्नृणां दर्शयन्तम् सदा भावये हृत्सरोजे गुहं तम् गिरो मन्निवासे नरायेऽधिरूढाः तदा पर्वते राजते तेऽधिरूढाः इतीव ब्रुवन् गन्धशैलाधिरूढः सदेवो मुदे मे सदा षण्मुखोऽस्तु महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनार्तिं हरन्तं श्रयामो गुहं तं लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसञ्छन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम् रणद्धं सके मञ्जुलेऽत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे मनः षट्पदो मे भवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे सुवर्णाभदिव्याम्बरैर्भासमानां क्वणत्किङ्किणि मेखलाशोभमानां लसद्धेमपट्टेन विद्योतमानां कटिम्भावये स्कन्दते दीप्यमानाम् पुलिन्देशकन्याघनाभोगतुङ्गस्तनालिङ्गनासक्त काश्मीररागं नमस्याम्यहं तारकारे तवोरः स्वभक्तावने सर्वदा सानुरागम् विधो क्लृप्तदण्डान् स्वलीलाधृताण्डान् निरस्ते भशुण्डान् द्विषत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्त्राणशौण्डान् सदा ते प्रचण्डान् श्रये बाहुदण्डान् सदा शारदाषण्मृगाङ्का यदि स्युः समुद्यन्त एव स्थिताश्चेत्समन्तात् सदा पूर्णबिम्बाः कलङ्कैश्च हीनाः तदा त्वन्मुखानां ब्रुवे स्कन्दसाम्यम् स्फुरन्मन्दहासैः सहंसानि चञ्चत्कटाक्षावलीभृङ्गसङ्घोज्ज्वलानि सुधास्यन्ति बिम्बाधराणीशसूनो तवालोकये षण्मुखाम्भोरुहाणि विशालेषु कन्नान्तदीर्घेष्वजस्रं दयास्यन्दिषु द्वादशस्वीक्षणेषु
महीषत् कटाक्षस् सकृत् पातितश्चेत् भवेत्ते दयाशील काना महानिः। सुताङ्गोद्भवो मेऽसि जीवेति षड्धा चपन्मन्त्रमेषो मुदा जिघ्रते यान् जगद्भारभृद्भ्यो जगन्नाथ तेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः। स्फुरद्रत्नकेयोरहाराभिरामः चलत्कुण्डल श्रीलसद्गण्डभागः कटोपीतवासाः करे चारुशक्तिः पुरस्तान्ममास्ताम् पुरारेस्तनूजः। इहायाहि वत्सेति हस्तान् प्रसार्याह्वयत्यादराच्छङ्करे मातुरङ्गात् समुत्पत्यतातम् शयन्तम् कुमारम् हराश्लिष्टगात्रम् भजे बालमूर्तिम्। कुमारेश सूनो गुहस्कन्द सेनापते शक्तिपाणे मयूराधिरूढ पुलिन्दात्मजाकान्त भक्तार्तिहारिन् प्रभो तारकारे सदा रक्षमां त्वम्। प्रशान्तेन्द्रिये नष्टसंज्ञे विचेष्टे कफोद्गारि वक्त्रे भयोत्कम्पि गात्रे प्रयाणोन्मुखे मय्यनाथे तदानीम् द्रुतम् मे दयालो भवाग्रे गुहत्वम्। कृतान्तस्य दूतेषु चण्डेषु कोपात् दहच्छिन्धिभिन्धीति माम् तर्जयत्सु मयूरम् समारुह्यमाभैरिति त्वम् पुरःशक्तिपाणिर्ममायाहि शीघ्रम्। प्रणम्या सकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारम् न वक्तुम् क्षमोऽहम् तदानीम् कृपाब्धेन कार्यान्तकाले मनागप्युपेक्षा। सहस्राण्डभोक्ता त्वया शूरनाम हतस्तारकः सिंहवक्त्रश्च दैत्यः ममान्तर्हृदिस्थम् मनःक्लेशमेकम् नहंसि प्रभो किम् करोमि क्वयामि। अहम् सर्वदा दुःखभारावसन्नो भवान् दीनबन्धुस्त्वदन्यम् न याचे भवद्भक्तिरोधम् सदा क्लृप्तबाधम् ममाधिम् द्रुतम् नाशयो मासुत त्वम्। अपस्मारकुष्ठक्षयार्षप्रमेह ज्वरोन्मादगुल्मादिरोगा महान्तः पिशाचाश्च सर्वे भवत्पत्रभूतिम् विलोक्य क्षणात् तारकारे द्रवन्ते। त्रिषिस्कन्दमूर्तिश्रुतौ स्कन्दकीर्तिः मुखे मे पवित्रम् सदा तच्चरित्रम् करे तस्य कृत्यम् वपुस्तस्य भृत्यम् गुहे सन्तु लीना ममाशेषभावाः। मुनीनामुताहो नृणाम् भक्तिभाजाम् अभीष्टप्रदास्सन्ति सर्वत्र देवाः। नृणामन्त्यजानामपि स्वार्थजाने गुहाद्देवमन्यम् न जाने न जाने। कलत्रम् सुता बन्धुवर्गः पशुर्वा नरो वाथ नारि गृहे ये मदीयाः यजन्तो नमन्तस्तुवन्तो भवन्तम् स्मरन्तश्च ते सन्तु सर्वे कुमार। मृगाः पक्षिणो दंशका ये च दुष्टाः तथा व्याधयो बाधका ये मदङ्गे भवच्छक्तितीक्ष्णाग्रभिन्ना सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्च शैल। जनित्री पिता च स्वपुत्रापराधम् सहेते न किम् देवसेनाधिनाथ। अहम् चातिबालो भवान् लोकतातः क्षमस्वापराधम् समस्तम् महेश। नमः केकिने शक्तये चापि तुभ्यम् नमश्चागतुभ्यम् नमः कुक्कुटाय
நமசிந்தவே சிந்துதேசாய துப்யம் புனஸ்கந்தமூர்த்தே நமஸ்தே நமோஸ்து. ஜயானந்த பூமன் ஜயா பாரதாமன் ஜயா மோககீர்த்தே ஜயானந்த மூர்த்தே ஜயானந்த சிந்தோ ஜயாசேஷ பந்தோ ஜயத்வம் சதா முக்திதானேஷ சூனு. புஜங்காக்ய வ்ருத்தேன க்ருப்தம் ஸ்தவம்யஹ படேத் பக்தி யுக்தோ குஹம் சம்ப்ரணம்ய ஸ்வபுத்ரான் கலத்ரம் தனம் தீர்க்மாயுஹ லபேத்ஸ்கந்தசாயுஜ்யமந்தே நரஸ்ஸஹ லபேத்ஸ்கந்தசாயுஜ்யமந்தே.